हावेरी इति जनपदस्य परिचयः। भारतदेशे कर्णाटकराज्ये एकं जनपदं वर्तते हावेरी इति नाम्ना। तस्य जनपदस्य परिचयं कर्तुम् अहमत्र अस्मि। नमस्ते, मम नाम सान्वी। आगच्छन्तु, इदानीम् अस्मत् जनपदस्य परिचयं प्राप्नुमः। हावेरी जनपदं कर्णाटकराज्यस्य हृदयस्थले स्थितमेकः जनपदप्रदेशः अस्ति। अस्मिन् प्रदेशे इतिहासः, संस्कृतिः, प्राकृतिकसौन्दर्यं च सम्यक् सम्मिलितं वर्तते। ऐतिहासिकदृष्ट्या हावेरी जनपदं चालुक्य, राष्ट्रकूट, कदम्ब इत्यादीनां शक्तिशालीनां राजवंशानां शासकीयभागः आसीत्। एतेषां सम्बन्धानां 13 अधिकानि शिलालेखानि उपलभ्यन्ते। इमानि शिलालेखानि अधीतानि चेत् दक्षिणभारतीय मध्ययुगीन राजनीतिः, संस्कृतिः च प्रकाश्यते। स्वतन्त्रभारते पूर्वं धारवाडजनपदे स्थितोऽयं प्रदेशं 1790-शततमे वर्षे पृथक् जनपदत्वेन प्रकल्पितः। अयं प्रदेशः अनेकेषां महनीयानां साहित्यकाराणाम् आध्यात्मिकमहात्मानां जन्मभूमिरस्ति। तत्र उल्लेखार्हः केचन सन्ति इत्थम्: कनकदासः, सर्वज्ञः, डॉक्टर् वी.कृ. गोकाकः, शिशुनाळशरीफः, गळगनाथः, पञ्चाक्षरी गवाई, मैलारमहादेव इत्यादयः। अत्रत्यः आहारक्रमः किञ्चित् विशिष्ट एव परिगण्यते। उत्तरकर्णाटकस्य आहारस्य विशेषं स्वादम् अत्र द्रष्टुं शक्नुमः। यवनाळधान्यद्वारा निर्मीयमाणाः रोटिकाः, बाजेरा इति धान्यद्वारा निर्मिताः रोटिकाश्च विशिष्टं स्थानं भजन्ते। विशेषतः ब्याडगी इति प्रभेदस्य रक्तवर्णशुष्कमरीचिकाः अत्र प्रसिद्धं भजन्ते। एतेषाम् उज्ज्वलवर्णः, सौम्यकटुत्वं च जगद्विख्यातिं भजन्ते। एला इति सम्भारपदार्थः आधिक्येन उपलभ्यतः इत्यतः अयं प्रदेशः कन्नडभाषायां यालक्की कंपिननाडु इति मनोहरं नाम अपि धरति।